दशमस्कन्धः अथ त्रयोविंशोऽध्यायः 23rd chapter रागं हिन्दोलम् गोपाऊचुः राम राम महावीर्य कृष्णदुष्टनिबर्हणा एषा वै बाधते क्षुण्णः तच्चार्तिं कर्तुमर्हतः श्रीशुक उवाच इति विज्ञापितो गोपैः भगवान् देवकीसुतः भक्ताया विप्रभार्यायाः प्रसीदन् इदमब्रवीत् प्रयात देवयजनं ब्राह्मणा ब्रह्मवादिनः सत्रमागीरसं नाम ह्यासते स्वर्गकाम्यया तत्र गत्वा उदनं गोपा याचदास्मद्विसर्जिताः कीर्तयन्तो भगवत आर्यस्य मम चापीदा इत्यादिष्ट्या भगवता गत्वा याचन्त ते तथा कृताञ्जलिपुटा विप्राणे दण्डवत्पतिता भुवि हे भूमिदेवा शृणुते कृष्णस्यादेशकारिणः प्राप्ता जानीत भद्रं वो गोपान्नो रामचोदिता काश्चारयन्तौ विदूर ओदनं रामाच्युतौ गोलशतो बुभुक्षितौ तयोर्द्विजा ओदनमर्तिनोर्यदि श्रद्धा च मो यच्च तदन्नवित्तमाः दीक्षाया पशुसंस्थायाः सौत्रामन्यास्य सप्तमाः अन्यत्र दीक्षितस्यापि नाश्नम् अश्नन् हि दुष्यति इति ते भगवत्याज्ञां शृण्वतोऽपि न शुश्रुवुः क्षुद्राशा भूरिकर्माणः बालिशा वृद्धमानिनः देशकाल पृथग्द्रव्यं मन्त्रतन्त्रनिद्विजोग्रयः देवता यजमानस्य क्रतुर्धर्मश्च यन्मयः तं ब्रह्म परमं साक्षात् भगवन्तं मधोक्षदम् मनुष्यदृष्ट्या दुष्प्रज्ञा मर्त्यात्मानो न मे नीले न ते यदोमिति स्फुरुः न नेति च परन्तप गोपा निराशा प्रत्येत्य ततो कृष्णरामयोः तदुपाकर्ण्य भगवान् रहस्य जगदीश्वरः व्याजहार पुनर्गोपान् दर्शन् लौकिकीं गतिं मां ज्ञापयत पत्नीभ्यः ससकर्षणम् आगतम् दास्यन्ति कामं मन्नं वः स्निग्धा मयूषिता धिया गत्वा तपत्नीशालायां दृष्ट्वा सेनास्वलङ्कृता नत्वा द्विजसती गोपाः प्रशिदा इदमब्रुवन् नभो वा विप्रपत्नीभ्यः निबोधत वचांसि नः इतो विदूरे चरता कृष्णेन इहेषिता वयम् काश्चारयन् स गोपालैः स रामो दूरमागतः बुभुक्षितस्य तस्यान्नं सानुगस्य प्रदीयताम् श्रुत्वाच्युतमुपायातं नित्यमादर्शनोत्सुकाः तत्कथा क्षिप्तमनसः बभूवुर्जातसम्भ्रमाः चतुर्विधं बहुगुणम् अन्नमादाय भाजनैः अभिसस्रुप्रियं सर्वाः समुद्रमिव निम्नगाः निषिध्यमानाः पतिभिः भ्रातृभिर्बन्धुभिः सुतैः भगवती उत्तमश्लोके दीर्घश्रुतधृताश्रयाः यमुनोपवने अशोकनवपल्लवमण्डिते विचरन्तं वृतं गोपैः साग्रजं ददृशु स्त्रियः श्यामं हिरण्यपरिधिं वनमाल्यवर्गधातु प्रवालनटवेशमनुवृतांस्य विन्यस्तहस्तमितरेण दुनानमब्जं कर्णोत्पलालककपोलमुखाब्जहासं प्रायश्रुतप्रियतमोदय कर्णपूरैः यस्मिन्निमग्नमनसः तन्मदाक्षिरन्ध्रैः अन्तःप्रवेश्य सुचिरं परिरप्यतापं प्राज्ञं तत् यथाभिमतयो विजहुर्नरेन्द्र तास्तदा त्यक्तसर्वाशाः प्राप्ताः तदृक्षया विज्ञाया किल दृग्द्रष्टा प्राह प्रहसितारणः स्वागतं वो महाभागा आस्यतां करवाम किं यन्नो दीक्षया प्राप्ता उपपन्नमिदं गिवः नन्वद्दा मयि कुर्वन्ति कुशला स्वार्थदर्शनाः अहैतुक्यव्यवहिता भक्ति आत्मप्रियेयता प्राणबुद्धिमनस्वात्मधारावत्यधनादयः यत्सम्पर्कात् प्रिया आसन् तदकोऽन्वपरः प्रियः तद्याददेवयजनं पतयो वो द्विजात्ययः स्वसत्रं पारयिष्यन्ति युष्माभिः गृहमेदिनिः
पत्यऊचुः मैवं विभोर्हति भवान् कथितुं नृशंसम् सत्यं कुरुष्व निगमं तव पादमूलम् प्राप्ता वयं तुलसीदामपदावसृष्टम् केशैर्निवोढुमतिलङ्घ्य समस्तबन्धून् गृह्णन्ति नो न पदयः पितरो सुतावा न भ्रातृबन्धुसुहृद कुत एव चान्ये तस्मात् भवत्प्रपदयोः पतितात्मनाम्नो नान्या भवेत् गतिररिन्दम तद्विधेहि श्री भगवानुवाच पतयो नाभ्यसूयेरन् पितृभ्रातृसुतादयः लोकाच्च वो मयोपेता देवाप्यनुमन्यते न प्रीतये अनुरागाय ह्यङ्गसङ्गो नृणामिह तन्मनो मयि युञ्जान अचिरात्मामवाप्स्यत श्रीशुकोवाच इत्युक्त्वा द्विजपत्न्यस्ता यज्ञवाटं पुनर्गताः ते च अनसूयवस्वाभिः स्त्रीभिः सत्रम् अपानयन् तत्रैका विधृता भर्त्रा भगवन्तं यथा श्रुतं हृदा उपगुह्य विजहो देहं कर्मानुबन्धनं भगवानपि गोविन्दः तेनैवानेन गोपकान् चतुर्विधेन आशयित्वा स्वयं च बुभुजे प्रभुः एवं लीला नरवपुः निलोकम् अनुशीलयन् रेमे गोपगोपीनां रमयन् रूपवाकृतैः यथानुस्मृत्य विप्रास्ते अन्वदप्यन् कृतागसः यद्विश्वेश्वरयोर्याज्ञामहन् द्रिविडम्बयोः दृष्ट्वा श्रीणा भगवती कृष्णे भक्तिम् अलौकिके आत्मानं च तया हीनम् अनुतप्ता व्यगर्हयन् दिग्जन्मनस्त्रिविद्यां दिग्व्रतं दिग्बहुज्ञता दिक्कुलं दिक्क्रियादाक्ष्यं विमुखा ये तु अधोक्षजे नूनं भगवतो माया योगिनामपि मोहिने यद्वयं गुरवो नृणां स्वार्थे मुह्यामहे द्विजाः अहो पश्यत नारीणामपि कृष्णे जगद्गुरौ दुरन्तभावं यो विद्यन् मृत्युपाशान् गृहाभिधात् नासां दुजाति संस्कारः न निवासो गुरौ अपि न तपो न आत्ममीमांसा न शौचं न क्रियाशुभाः अथापि उत्तमश्लोके कृष्णे योगेश्वरेश्वरे भक्तिः दृढा न च अस्माकं संस्कारात् इदं मतामपि अनुस्वार्थविमूढानां प्रवक्तानां गृहे हया अहो न स्मारयामास गोपवाक्यै सताराङ्गदिः अन्यथा पूर्णकामस्य कैवल्याद्यासु शापतेः ईशितव्यै किमस्माभिः ईशस्यै तद्विडम्बनम् इत्वान्यान् भजते यं श्रीः पादस्पर्शाचया सकृत् आत्मदोषापवर्गेण तद्याज्ञा जनमोहिने देशकालः पृथक् द्रव्यम् मंत्रतंत्र ऋत्विजोक्तयः देवता यजमानश्च क्रतुर्धर्मश्च यन्मयः स एष भगवान् साक्षात् विष्णुः योगेश्वरेश्वरः जातो यदुष्मिति अशृण्व अपि बूढा न विद्महे अहो वयं धन्यतमा येषां नः तादृशी स्त्रियः भक्त्या यासामतिर्जाता अस्माकं निश्चला हरो नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे यन्माया मोहितधियः भ्रमामः कर्मवत्मसु न वै न आद्यः पुरुषः स्वमाया मोहितात्मनाम् अविज्ञातानुभावानां चन्तुम् अर्हति अतिक्रमम् इति स्वागम् अनुस्मृत्य कृष्णे ते कृतकेलनाः दिदिक्षवोऽपि अच्युतयोः कंसात् भीता न चाचलम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे यज्ञपत्नी उद्धरणं नाम त्रयोविंशोऽध्यायः। श्री हरये नमः, श्री हरये नमः, श्री हरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।